श्रीदत्तात्रेयस्तोत्रम्। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीगुरुभ्यो नमः। ॐ अस्य श्रीदत्तात्रेयस्तोत्रमन्त्रस्य नारद ऋषिः दत्तात्रेयो देवता अनुष्ठुप् सकलकामनासिद्ध्यर्थे जपे विनियोगः। नारद उवाच अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापै प्रमुच्यते। मुण्डनं कौपीनं भस्मं योगपट्टं च धारयन् शैली शृङ्गी तथा मुद्रा दण्डपात्रजिनासनं कण्ठादौ पञ्च आधारी कण्ठमालाञ्च पादुकां कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिं। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते भक्तानां वरदो नित्यं स देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता पुष्पमालाधरो देवो स देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधर प्रभु सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। इति श्रीनारदोक्तं श्रीदत्तात्रेयस्तोत्रं सम्पूर्णम्। शुभं